सम्प्राप्तो मथुरां दिनार्तविगमे तत्रान्तरस्मिन् वसन् नारामे विहिताशनः सखिजनैर्यातः पुरीमीक्षितुं प्रापो राजपदं शिरश्रुति धृतव्यालोककौतूहला श्रीपुंसोऽद्यतगण्यपुण्यनिगलैर् आकृष्यमाणो किं त्वत्पादद्युतिवत्सरागसुभगाः त्वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पयोदररुचो लोलाभवदृष्टिवत् हारिण्यस्वदुरस्थलीवदयिते मन्दस्मितप्रौढिवन् नैर्मल्योलसिताकचौघरुचिवद् राजत्कलापाश्रिताः तासामाकलयन्नपाङ्गवलनैः मोदं प्रहर्षाद्भुत व्यालोलेषु जनेषु तत्र रजकं कञ्चित्पटीं प्रार्थयन् कस्तेदास्यति राजकीयवसनं त्याहीति तेनोदितः सद्यस्तस्य करेण शीशमरुताः सोऽप्यापपुण्यां गतिम् भूयो वायकमेकमायतमतिं तोषेण वेशोचितं दाश्वांसं स्वपदं निनेत सुकृतं को वेद जीवात्मनां मालाभिस्तवकैस्तवैरपि पुनर्मालाकृता मानितो भक्तिं तेन वृतां दिदेशितपरां लक्ष्मी च लक्ष्मीपते तुभ्यामब्जविलोचनं पति पुनर्दृष्ट्वाङ्गरागे त्वया दत्ते साधु किलाङ्गरागमददात् तस्यां महान्तं हृदि चित्तस्तामृजुतामतः प्रदयितुं रात्रेऽपि तस्या स्फुटं गृह्णन् मञ्जुकरेण तामुदनयत् तावज्जगत्सुन्दरी तावन्निश्चितवैभवास्तव विभो अत्यन्तपापाजना यत्किञ्चिद्ददते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकं गृह्णानः कुसुमादिकिञ्चन तदा मार्गे निबद्धाञ्जलिम् आतिष्ठं बतः यतोऽद्य विपुलाम् आर्तिं व्रजामि प्रभो येष्यामीति विमुक्तयापि भगवन् काले पादात्र्यातया दूरात् कातरया निरीक्षितगति त्वं प्राविशो गोपुरम् आघोषानुमितत्वदागममः हर्षोल्ललद्देवकी वक्षोजप्रगलत्पयोरसमिषात् त्वत्कीर्तिरन्तर्गताम् आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण नु तेजसानुपुरुषैर्दूरेण दत्तान्तरः सद्भिर्भूषितमर्चितं वरधनुर् मामेति वादात् पुरः प्रागृह्णासमरोपयः किल समा क्राञ्चीरभाङ्क्षीरपि स्वस्तं सक्षपणोत्सवस्य पुरतः प्रारम्भतूर्योपमः शापध्वंसमहाध्वनिस्तव विभो देवानरोमाञ्चयत् कंसस्यापि शरेपतुस्तुदितः कोदण्डखण्डद्वयी चण्डाव्याहतरक्षिपूरुषरवैर् उत्कूलितो भूत्वया
शिष्टैर्दुष्टजनैश्च दुष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदन् प्रविचरन् सायं गतो वाटिकां सीताम्ना सह राधिका विरहजं खेदं वदन् प्रस्वपन् आनन्दन्नवतारकार्यघटनात् वातेश संरक्ष माम्।